ॐ श्री गणेशाय नमः। अथ श्री शिवनामावली। अनादिमादिनायकम् इभीन्द्रचर्मवाशसं तमीश्वरं सदाशिवं नमाम्यहं महेश्वरम्। उमेशमूर्ध्वरेतसं ऋषीश्वरादिवन्दितं तमेकदन्तवत्सलं नमाम्यहं महेश्वरम्। तमेहिकप्रदं शिवं तमौषधीशभूषणं तमन्तकच्छिदं हरं नमाम्यहं महेश्वरम्। कपर्दिनं च कामदं किरातरूपधारिणं तथैव कीर्तिदं शिवं नमाम्यहं महेश्वरम्। कुमारतातमीश्वरं हिमाद्रिकूटवासिनं सदैव कृत्तिवाससं नमाम्यहं महेश्वरम्। करत्नलोचनं शिवं खकुन्तलं च शङ्करं तथा च खेचरीपतिं नमाम्यहं महेश्वरम्। गजेन्द्रचर्मवाससं च गङ्गवारिभूषणं गिरामधीश्वरं शिवं नमाम्यहं महेश्वरम्। नमामि घस्रलोचनं तथैव घर्घरीप्रियं तथा च घोररूपिणं नमाम्यहं महेश्वरम्। नमाम्यनङ्गनाशकं विहङ्गभक्षभूषणं सदैव सङ्कटान्तकं नमाम्यहं महेश्वरम्। चकोरबन्धुशेखरं सुचारुचन्द्रभूषणं चिताविभूतिभूषितं नमाम्यहं महेश्वरम्। नमामि छत्रकप्रियं च छागवाहनस्तुतं त्रिमूर्तिमीश्वरं शिवं नमाम्यहं महेश्वरम्। जटाधरं च जाह्नवीशमीश्वरं जितेन्द्रियं तथैव जीवरक्षकं नमाम्यहं महेश्वरम्। झसध्वजान्तकं शिवं तथा च झर्झरप्रियं त्र्यम्बकं त्रिलोचनं नमाम्यहं महेश्वरम्। अनेकपापसञ्चयान्तकं सदाशिवं हरं धनञ्जयास्त्रदायकं नमाम्यहं महेश्वरम्। नटं च नाट्यदैवतं जटाधरं नटेश्वरं जटाटवीगलज्जलं नमाम्यहं महेश्वरम्। शठान्तकं च नीलकण्ठमीश्वरं स्मरान्तकं गजादिनावगुण्ठितं नमाम्यहं महेश्वरम्। प्रचण्डताण्डवप्रियं मृडम्बिकण्डुसंस्तुतं षडाश्शतातमीश्वरं नमाम्यहं महेश्वरम्। नमामि धुण्डिराजतातमीश्वरं सदाशिवं भवान्तकं च भैरवं नमाम्यहं महेश्वरम्। नमामि रावणस्तुतं फणाधरेन्द्रभूषणं तथैव जिष्णुपूजितं नमाम्यहं महेश्वरम्। तपस्वी गम्यमीश्वरं च ताण्डवप्रियं शिवं तुरीयधामदायकं नमाम्यहं महेश्वरम्। सदैव सत्पथप्रियं व्यथाहरं कथाप्रियं कृशानुरेतसं शिवं नमाम्यहं महेश्वरम्। दयार्णवं च दानवेन्द्रपूजितं दिगम्बरं सदैव दीनबान्धवं नमाम्यहं महेश्वरम्। धराधरेन्द्रनन्दनीपतिं च धुर्जटिं तथा भवान्तकं मखान्तकं नमाम्यहं महेश्वरम्।
नगेशनन्दिनीपतिं च नागराजभूषणम् सुनीलकण्ठमीश्वरं नमाम्यहं महेश्वरम् हरीशमीश्वरं शिवं च पार्वतीपतिं तथा पिनाकपाणिमीश्वरं नमाम्यहं महेश्वरम् शुपीतसर्पभूषितं पुरत्रयादिनाशकं सुरेन्द्रपूजितं शिवं नमाम्यहं महेश्वरम् फणीन्द्रभूषणं हरं नटेश्वरं च शङ्करं सदाशिवं त्रिलोचनं नमाम्यहं महेश्वरम् सदैव बिल्वपूजितं बुधार्जितं पुरच्छिदं तथैव बन्धमोचकं नमाम्यहं महेश्वरम् भवं च भासुरं तथा सदैव भीमशङ्करम् भुजङ्गभूषणं शिवं नमाम्यहं महेश्वरम् महेश्वरं च मानदं च मित्रचन्द्रलोचनं तथैव मुक्तिदं मृडं नमाम्यहं महेश्वरम् नमामि यज्ञनाशकं च यामिनीशभूषणं युगान्तवह्निलोचनं नमाम्यहं महेश्वरम् रतिप्रियान्तकं शिवं च रामशत्रुपूजितं सदैव रुद्रमीश्वरं नमाम्यहं महेश्वरम् ललाटपट्टपावकं तथैव लाशकं शिवं सदैव शम्भुमीश्वरं नमाम्यहं महेश्वरम् वसन्तमित्रदाहकं विभूतिदेहभूषणं वृषध्वजं च शङ्करं नमाम्यहं महेश्वरम् शशाङ्कमौलिमीश्वरं च शाम्भवीप्रियं शिवं तथैव शूलधारिणं नमाम्यहं महेश्वरम् षडाश्यतातमीश्वरं च षाडवप्रियं हरं कपालिनं स्मरान्तकं नमाम्यहं महेश्वरम् सदाशिवं च सिद्धिदं सुरासुरेन्द्रपूजितं सदैव सोमनायकं नमाम्यहं महेश्वरम् हरं हिमाद्रिजापतिं तथा च हीरकप्रभुं हुताशनेक्षणं हरं नमाम्यहं महेश्वरम् शताधिकां शिवाभिधानमालिकां पठेन्नरः सुखं लभेत जीविते शङ्करप्रसादतः अकारादिहकारान्तं मातृकावर्णसंयुतं शिवस्तोत्रमिदं पुण्यं यः पठेत् स सुखी भवेत् शिवनामावली दिव्यां महादेवेन गुल्फितां यः कण्ठे धारये रम्यां शिवस्तस्य प्रसीदतु अनादिमादिनायकम् इभेन्द्रचर्मवाससं तमीश्वरं सदाशिवं नमाम्यहं महेश्वरम् उमेशमूर्ध्वरेतसं ऋषीश्वरादिवन्दितं तमेकदन्तवत्सलं नमाम्यहं महेश्वरम् तमेहिकप्रदं शिवं तमौषधीशभूषणं तमन्तकच्छिदं हरं नमाम्यहं महेश्वरम् कपर्दिनं च कामदं किरातरूपधारिणं तथैव कीर्तिदं शिवं नमाम्यहं महेश्वरम् कुमारतातमीश्वरं हिमाद्रिकूटवासिनं सदैव कृत्तिवाससं नमाम्यहं महेश्वरम् करत्नलोचनं शिवं खकुन्तलं च शङ्करं
तथा च खेचरीपतिं नमाम्यहं महेश्वरम् गजेन्द्रचर्मवाससं च अङ्गवारिभूषणम् गिरामधीश्वरं शिवं नमाम्यहं महेश्वरम् नमामि घस्रलोचनं तथैव घर्घरीप्रियम् तथा च घोररूपिणं नमाम्यहं महेश्वरम् नमाम्यनङ्गनाशकं विहङ्गभक्षभूषणम् सदैव सङ्कटान्तकं नमाम्यहं महेश्वरम् चकोरबन्धुशेखरं सुचारुचन्द्रभूषणम् चिताविभूतिभूषितं नमाम्यहं महेश्वरम् नमामि छत्रकप्रियं च छागवाहनस्तुतम् त्रिमूर्तिमीश्वरं शिवं नमाम्यहं महेश्वरम् जटाधरं च जाह्नवीशमीश्वरं जितेन्द्रियम् तथैव जीवरक्षकं नमाम्यहं महेश्वरम् झसध्वजान्तकं शिवं तथा च झर्झरप्रियम् त्र्यम्बकं त्रिलोचनं नमाम्यहं महेश्वरम् अनेकपापसञ्चयान्तकं सदाशिवं हरम् धनञ्जयास्त्रदायकं नमाम्यहं महेश्वरम् नटं च नाट्यदैवतं जटाधरं नटेश्वरम् जटाटवीगलज्जलं नमाम्यहं महेश्वरम् शठान्तकं च नीलकण्ठमीश्वरं स्मरान्तकम् गजादिनावगुण्ठितं नमाम्यहं महेश्वरम् प्रचण्डताण्डवप्रियं मृडम्बिकण्डुसंस्तुतम् षडाश्शतातमीश्वरं नमाम्यहं महेश्वरम् नमामि धुण्डिराजतातमीश्वरं सदाशिवम् भवान्तकं च भैरवं नमाम्यहं महेश्वरम् नमामि रावणस्तुतं फलाधरेन्द्रभूषणम् तथैव जिष्णुपूजितं नमाम्यहं महेश्वरम् तपस्वी गम्यमीश्वरं च ताण्डवप्रियं शिवम् तुरीयधामदायकं नमाम्यहं महेश्वरम् सदैव शतपथप्रियं व्यथाहरं कथाप्रियं कृशानुरेतसं शिवं नमाम्यहं महेश्वरम् दयार्णवं च दानवेन्द्रपूजितं दिगम्बरम् सदैव दीनबान्धवं नमाम्यहं महेश्वरम् धराधरेन्द्रनन्दनीपतिं च धुर्जटिं तथा भवान्तकं मखान्तकं नमाम्यहं महेश्वरम् नगेशनन्दिनीपतिं च नागराजभूषणम् सुनीलकण्ठमीश्वरं नमाम्यहं महेश्वरम् हरीशमीश्वरं शिवं च पार्वतीपतिं तथा पिनाकपाणिमीश्वरं नमाम्यहं महेश्वरम् शुपीतसर्पभूषितं पुरत्रयादिनाशकम् सुरेन्द्रपूजितं शिवं नमाम्यहं महेश्वरम् फणीन्द्रभूषणं हरं नटेश्वरं च शङ्करम् सदाशिवं त्रिलोचनं नमाम्यहं महेश्वरम् सदैव बिल्वपूजितं बुधार्जितं पुरच्छिदम् तथैव बन्धमोचकं नमाम्यहं महेश्वरम् भवं च भासुरं तथा सदैव भीमशङ्करम् भुजङ्गभूषणं शिवं नमाम्यहं महेश्वरम् महेश्वरं च मानदं च मित्रचन्द्रलोचनम्
तथैव मुक्तिदं दृढं नमाम्यहं महेश्वरम् नमामि यज्ञनाशकं च यामिनीशभूषणम् युगान्तवह्निलोचनं नमाम्यहं महेश्वरम् रतिप्रियान्तकं शिवं च रामशत्रुपूजितं सदैव रुद्रमीश्वरं नमाम्यहं महेश्वरम् ललाटपट्टपावकं तथैव लाशकं शिवं सदैव शम्भुमीश्वरं नमाम्यहं महेश्वरम् वसन्तमित्रदाहकं विभूतिदेहभूषणं वृषध्वजं च शङ्करं नमाम्यहं महेश्वरम् शशाङ्कमौलिमीश्वरं च शाम्भवीप्रियं शिवं तथैव शूलधारिणं नमाम्यहं महेश्वरम् षडाश्यतातमीश्वरं च षाडवप्रियं हरं कपालिनं स्मरान्तकं नमाम्यहं महेश्वरम् सदाशिवं च सिद्धिदं सुरासुरेन्द्रपूजितं सदैव सोमनायकं नमाम्यहं महेश्वरम् हरं हिमाद्रिजापतिं तथा च हीरकप्रभुं हुताशने क्षणं हरं नमाम्यहं महेश्वरम् शताधिकां शिवाभिधानमालिकां पठेन्नरः सुखं लभेत जीविते स शङ्करप्रसादतः अकारादिहकारान्तं मातृकावर्णसंयुतं शिवस्तोत्रमिदं पुण्यं यः पठेत् स सुखी भवेत् शिवनामावली दिव्यां महादेवेन गुल्फितां यः कण्ठे धारये रम्यां शिवस्तस्य प्रसीदतु अनादिमादिनायकम् इभेन्द्रचर्मवाससं तमीश्वरं सदाशिवं नमाम्यहं महेश्वरम् उमेशमूर्ध्वरेतसं ऋषीश्वरादिवन्दितं तमेकदन्तवत्सलं नमाम्यहं महेश्वरम् तमेहिकप्रदं शिवं तमौषधीशभूषणं तमन्तकच्छिदं हरं नमाम्यहं महेश्वरम् कपर्दिनं च कामदं किरातरूपधारिणं तथैव कीर्तिदं शिवं नमाम्यहं महेश्वरम् कुमारतातमीश्वरं हिमाद्रिकूटवासिनं सदैव कृत्तिवाससं नमाम्यहं महेश्वरम् करत्नलोचनं शिवं खकुन्तलं च शङ्करं तथा च खेचरीपतिं नमाम्यहं महेश्वरम् गजेन्द्रचर्मवाससं च गङ्गवारिभूषणं गिरामधीश्वरं शिवं नमाम्यहं महेश्वरम् नमामि घस्रलोचनं तथैव घर्घरीप्रियं तथा च घोररूपिणं नमाम्यहं महेश्वरम् नमाम्यनङ्गनाशकं विहङ्गभक्षभूषणं सदैव सङ्कटान्तकं नमाम्यहं महेश्वरम् चकोरबन्धुशेखरं सुचारुचन्द्रभूषणं चिताविभूतिभूषितं नमाम्यहं महेश्वरम् नमामि छत्रकप्रियं च छागवाहनस्तुतं त्रिमूर्तिमीश्वरं शिवं नमाम्यहं महेश्वरम् जटाधरं च जाह्नवीशमीश्वरं जितेन्द्रियं तथैव जीवरक्षकं नमाम्यहं महेश्वरम्
झसध्वजान्तकं शिवं तथा च झर्झरप्रियं त्र्यम्बकं त्रिलोचनं नमाम्यहं महेश्वरम् अनेकपापसञ्चयान्तकं सदाशिवं हरम् धनञ्जयास्त्रदायकं नमाम्यहं महेश्वरम् नटं च नाट्यदैवतं जटाधरं नटेश्वरम् जटाटवीगलज्जलं नमाम्यहं महेश्वरम् शठान्तकं च नीलकण्ठमीश्वरं स्मरान्तकं गजादिनावगुण्ठितं नमाम्यहं महेश्वरम् प्रचण्डताण्डवप्रियं मृडम्बिकण्डुसंस्तुतं षडाश्यतातमीश्वरं नमाम्यहं महेश्वरम् नमामि धुण्डिराजतातमीश्वरं सदाशिवं भवान्तकं च भैरवं नमाम्यहं महेश्वरम् नमामि रावणस्तुतं फलाधरेन्द्रभूषणं तथैव जिष्णुपूजितं नमाम्यहं महेश्वरम् तपस्वी गम्यमीश्वरं च ताण्डवप्रियं शिवं तुरीयधामदायकं नमाम्यहं महेश्वरम् सदैव सत्पथप्रियं व्यथाहरं कथाप्रियं कृशानुरेतसं शिवं नमाम्यहं महेश्वरम् दयार्णवं च दानवेन्द्रपूजितं दिगम्बरं सदैव दीनबान्धवं नमाम्यहं महेश्वरम् धराधरेन्द्रनन्दनीपतिं च धुर्जटिं तथा भवान्तकं मखान्तकं नमाम्यहं महेश्वरम् नगेशनन्दिनीपतिं च नागराजभूषणं सुनीलकण्ठमीश्वरं नमाम्यहं महेश्वरम् हरीशमीश्वरं शिवं च पार्वतीपतिं तथा पिनाकपाणिमीश्वरं नमाम्यहं महेश्वरम् शुपीतसर्पभूषितं पुरत्रयादिनाशकं सुरेन्द्रपूजितं शिवं नमाम्यहं महेश्वरम् फणीन्द्रभूषणं हरं नटेश्वरं च शङ्करं सदाशिवं त्रिलोचनं नमाम्यहं महेश्वरम् सदैव बिल्वपूजितं बुधार्जितं पुरच्छिदं तथैव बन्धमोचकं नमाम्यहं महेश्वरम् भवं च भासुरं तथा सदैव भीमशङ्करम् भुजङ्गभूषणं शिवं नमाम्यहं महेश्वरम् महेश्वरं च मानदं च मित्रचन्द्रलोचनं तथैव मुक्तिदं मृडं नमाम्यहं महेश्वरम् नमामि यज्ञनाशकं च यामिनीशभूषणं युगान्तवह्निलोचनं नमाम्यहं महेश्वरम् रतिप्रियान्तकं शिवं च रामशत्रुपूजितं सदैव रुद्रमीश्वरं नमाम्यहं महेश्वरम् ललाटपट्टपावकं तथैव लाशकं शिवं सदैव शम्भुमीश्वरं नमाम्यहं महेश्वरम् वसन्तमित्रदाहकं विभूतिदेहभूषणं वृषध्वजं च शङ्करं नमाम्यहं महेश्वरम् शशाङ्कमौलिमीश्वरं च शाम्भवीप्रियं शिवं तथैव शूलधारिणं नमाम्यहं महेश्वरम् षडाश्यतातमीश्वरं च षाडवप्रियं हरं कपालिनं स्मरान्तकं नमाम्यहं महेश्वरम्
सदाशिवं च सिद्धिदं सुरासुरेन्द्रपूजितं सदैव सोमनायकं नमाम्यहं महेश्वरम् हरं हिमाद्रिजापतिं तथा च हीरकप्रभुं हुताशने क्षणं हरं नमाम्यहं महेश्वरम् शताधिकां शिवाभिधानमालिकां पठेन्नरः सुखं लभेत जीविते स शङ्करप्रसादतः अकारादिहकारान्तं मातृकावर्णसंयुतं शिवस्तोत्रमिदं पुण्यं यः पठेत् स सुखी भवेत् शिवनामावली दिव्यां महादेवेन गुल्फितां यः कण्ठे धारये रम्यां शिवस्तस्य प्रसीदतु अनादिमादिनायकम् इभेन्द्रचर्मवाससं तमीश्वरं सदाशिवं नमाम्यहं महेश्वरम् उमेशमूर्ध्वरेतसं ऋषीश्वरादिवन्दितं तमेकदन्तवत्सलं नमाम्यहं महेश्वरम् तमेहिकप्रदं शिवं तमौषधीशभूषणं तमन्तकच्छिदं हरं नमाम्यहं महेश्वरम् कपर्दिनं च कामदं किरातरूपधारिणं तथैव कीर्तिदं शिवं नमाम्यहं महेश्वरम् कुमारतातमीश्वरं हिमाद्रिकूटवासिनं सदैव कृत्तिवाससं नमाम्यहं महेश्वरम् करत्नलोचनं शिवं खकुन्तलं च शङ्करं तथा च खेचरीपतिं नमाम्यहं महेश्वरम् गजेन्द्रचर्मवाससं च गङ्गवारिभूषणं गिरामधीश्वरं शिवं नमाम्यहं महेश्वरम् नमामि घस्रलोचनं तथैव घर्घरीप्रियं तथा च घोररूपिणं नमाम्यहं महेश्वरम् नमाम्यनङ्गनाशकं विहङ्गभक्षभूषणं सदैव सङ्कटान्तकं नमाम्यहं महेश्वरम् चकोरबन्धुशेखरं सुचारुचन्द्रभूषणं चिताविभूतिभूषितं नमाम्यहं महेश्वरम् नमामि छत्रकप्रियं च छागवाहनस्तुतं त्रिमूर्तिमीश्वरं शिवं नमाम्यहं महेश्वरम् जटाधरं च जाह्नवीशमीश्वरं जितेन्द्रियं तथैव जीवरक्षकं नमाम्यहं महेश्वरम् झषध्वजान्तकं शिवं तथा च झर्झरप्रियं त्र्यम्बकं त्रिलोचनं नमाम्यहं महेश्वरम् अनेकपापसञ्चयान्तकं सदाशिवं हरं धनञ्जयास्त्रदायकं नमाम्यहं महेश्वरम् नटं च नाट्यदैवतं जटाधरं नटेश्वरं जटाटवीगलज्जलं नमाम्यहं महेश्वरम् शठान्तकं च नीलकण्ठमीश्वरं स्मरान्तकं गजादिनावगुण्ठितं नमाम्यहं महेश्वरम् प्रचण्डताण्डवप्रियं मृडम्बिकण्डुसंस्तुतं षडाश्शतातमीश्वरं नमाम्यहं महेश्वरम् नमामि धुण्डिराजतातमीश्वरं सदाशिवं भवान्तकं च भैरवं नमाम्यहं महेश्वरम् नमामि रावणस्तुतं फलाधरेन्द्रभूषणं
तथैव जिष्णुपूजितं नमाम्यहं महेश्वरम् तपस्वी गम्यमीश्वरं च ताण्डवप्रियं शिवम् तुरीयधामदायकं नमाम्यहं महेश्वरम् सदैव सत्पथप्रियं व्यथाहरं कथाप्रियम् कृशानुरेतसं शिवं नमाम्यहं महेश्वरम् दयार्णवं च दानवेन्द्रपूजितं दिगम्बरम् सदैव दीनबान्धवं नमाम्यहं महेश्वरम् धराधरेन्द्रनन्दनीपतिं च धुर्जटिं तथा भवान्तकं मखान्तकं नमाम्यहं महेश्वरम् नगेशनन्दिनीपतिं च नागराजभूषणम् सुनीलकण्ठमीश्वरं नमाम्यहं महेश्वरम् हरीशमीश्वरं शिवं च पार्वतीपतिं तथा पिनाकपाणिमीश्वरं नमाम्यहं महेश्वरम् शुपीतसर्पभूषितं पुरत्रयादिनाशकं सुरेन्द्रपूजितं शिवं नमाम्यहं महेश्वरम् फणीन्द्रभूषणं हरं नटेश्वरं च शङ्करं सदाशिवं त्रिलोचनं नमाम्यहं महेश्वरम् सदैव बिल्वपूजितं बुधार्जितं पुरच्छिदं तथैव बन्धमोचकं नमाम्यहं महेश्वरम् भवं च भासुरं तथा सदैव भीमशङ्करम् भुजङ्गभूषणं शिवं नमाम्यहं महेश्वरम् महेश्वरं च मानदं च मित्रचन्द्रलोचनं तथैव मुक्तिदं मृडं नमाम्यहं महेश्वरम् नमामि यज्ञनाशकं च यामिनीशभूषणम् युगान्तवह्निलोचनं नमाम्यहं महेश्वरम् रतिप्रियान्तकं शिवं च रामशत्रुपूजितं सदैव रुद्रमीश्वरं नमाम्यहं महेश्वरम् ललाटपट्टपावकं तथैव लाशकं शिवं सदैव शम्भुमीश्वरं नमाम्यहं महेश्वरम् वसन्तमित्रदाहकं विभूतिदेहभूषणं वृषध्वजं च शङ्करं नमाम्यहं महेश्वरम् शशाङ्कमौलिमीश्वरं च शाम्भवीप्रियं शिवं तथैव शूलधारिणं नमाम्यहं महेश्वरम् षडाश्यतातमीश्वरं च षाडवप्रियं हरं कपालिनं स्मरान्तकं नमाम्यहं महेश्वरम् सदाशिवं च सिद्धिदं सुरासुरेन्द्रपूजितं सदैव सोमनायकं नमाम्यहं महेश्वरम् हरं हिमाद्रिजापतिं तथा च हीरकप्रभुं हुताशने क्षणं हरं नमाम्यहं महेश्वरम् शताधिकां शिवाभिधानमालिकां पठेन्नरः सुखं लभेत जीविते शङ्करप्रसादतः अकारादिहकारान्तं मातृकावर्णसंयुतं शिवस्तोत्रमिदं पुण्यं यः पठेत् स सुखी भवेत्। शिवनामावली दिव्यां महादेवेन गुल्फितां यः कंठे धारये रम्यां शिवस्तस्य प्रसीदतु। अनादिमादिनायकम् इभेन्द्रचर्मवाससं तमीश्वरं सदाशिवं नमाम्यहं महेश्वरम्।
उमेशमूर्ध्वरेतशं ऋषीश्वरादिवन्दितम् तमेकदन्तवत्सलं नमाम्यहं महेश्वरम् तमेहिकप्रदं शिवं तमोषधीशभूषणम् तमन्तकच्छिदं हरं नमाम्यहं महेश्वरम् कपर्दिनं च कामदं किरातरूपधारिणं तथैव कीर्तिदं शिवं नमाम्यहं महेश्वरम् कुमारतातमीश्वरं हिमाद्रिकूटवासिनं सदैव कृत्तिवाससं नमाम्यहं महेश्वरम् करत्नलोचनं शिवं खकुन्तलं च शङ्करं तथा च खेचरीपतिं नमाम्यहं महेश्वरम् गजेन्द्रचर्मवाससं च गङ्गवारिभूषणं गिरामधीश्वरं शिवं नमाम्यहं महेश्वरम् नमामि घस्रलोचनं तथैव घर्घरीप्रियं तथा च घोररूपिणं नमाम्यहं महेश्वरम् नमाम्यनङ्गनाशकं विहङ्गभक्षभूषणं सदैव सङ्कटान्तकं नमाम्यहं महेश्वरम् चकोरबन्धुशेखरं सुचारुचन्द्रभूषणं चिताविभूतिभूषितं नमाम्यहं महेश्वरम् नमामि छत्रकप्रियं च छागवाहनस्तुतं त्रिमूर्तिमीश्वरं शिवं नमाम्यहं महेश्वरम् जटाधरं च जाह्नवीशमीश्वरं जितेन्द्रियं तथैव जीवरक्षकं नमाम्यहं महेश्वरम् झसध्वजान्तकं शिवं तथा च झर्झरप्रियं त्र्यम्बकं त्रिलोचनं नमाम्यहं महेश्वरम् अनेकपापसञ्चयान्तकं सदाशिवं हरं धनञ्जयास्त्रदायकं नमाम्यहं महेश्वरम् नटं च नाट्यदैवतं जटाधरं नटेश्वरं जटाटवीगलज्जलं नमाम्यहं महेश्वरम् शठान्तकं च नीलकण्ठमीश्वरं स्मरान्तकं गजादिनावगुण्ठितं नमाम्यहं महेश्वरम् प्रचण्डताण्डवप्रियं मृडम्बिकण्डुसंस्तुतं षडाश्यतातमीश्वरं नमाम्यहं महेश्वरम् नमामि धुण्डिराजतातमीश्वरं सदाशिवं भवान्तकं च भैरवं नमाम्यहं महेश्वरम् नमामि रावणस्तुतं फलाधरेन्द्रभूषणं तथैव जिष्णुपूजितं नमाम्यहं महेश्वरम् तपस्वी गम्यमीश्वरं च ताण्डवप्रियं शिवं तुरीयधामदायकं नमाम्यहं महेश्वरम् सदैव सत्पथप्रियं व्यथाहरं कथाप्रियं कृशानुरेतशं शिवं नमाम्यहं महेश्वरम् दयार्णवं च दानवेन्द्रपूजितं दिगम्बरं सदैव दीनबान्धवं नमाम्यहं महेश्वरम् धराधरेन्द्रनन्दनीपतिं च धुर्जटिं तथा भवान्तकं मखान्तकं नमाम्यहं महेश्वरम् नगेशनन्दिनीपतिं च नागराजभूषणं सुनीलकण्ठमीश्वरं नमाम्यहं महेश्वरम् हरीशमीश्वरं शिवं च पार्वतीपतिं तथा
पिनाकपाणिमीश्वरं नमाम्यहं महेश्वरम् शुपीतसर्पभूषितं पुरत्रयादिनाशकम् सुरेन्द्रपूजितं शिवं नमाम्यहं महेश्वरम् फणीन्द्रभूषणं हरं नटेश्वरं च शङ्करम् सदाशिवं त्रिलोचनं नमाम्यहं महेश्वरम् सदैव बिल्वपूजितं बुधार्जितं पुरच्छिदं तथैव बन्धमोचकं नमाम्यहं महेश्वरम् भवं च भासुरं तथा सदैव भीमशङ्करम् भुजङ्गभूषणं शिवं नमाम्यहं महेश्वरम् महेश्वरं च मानदं च मित्रचन्द्रलोचनं तथैव मुक्तिदं दृढं नमाम्यहं महेश्वरम् नमामि यज्ञनाशकं च यामिनीशभूषणम् युगान्तवह्निलोचनं नमाम्यहं महेश्वरम् रतिप्रियान्तकं शिवं च रामशत्रुपूजितं सदैव रुद्रमीश्वरं नमाम्यहं महेश्वरम् ललाटपट्टपावकं तथैव लाशकं शिवं सदैव शम्भुमीश्वरं नमाम्यहं महेश्वरम् वसन्तमित्रदाहकं विभूतिदेहभूषणं वृषध्वजं च शङ्करं नमाम्यहं महेश्वरम् शशाङ्कमौलिमीश्वरं च शाम्भवीप्रियं शिवं तथैव शूलधारिणं नमाम्यहं महेश्वरम् षडाश्यतातमीश्वरं च षाडवप्रियं हरं कपालिनं स्मरान्तकं नमाम्यहं महेश्वरम् सदाशिवं च सिद्धिदं सुरासुरेन्द्रपूजितं सदैव सोमनायकं नमाम्यहं महेश्वरम् हरं हिमाद्रिजापतिं तथा च हीरकप्रभुं हुताशने क्षणं हरं नमाम्यहं महेश्वरम् शताधिकां शिवाभिधानमालिकां पठेन्नरः सुखं लभेत जीविते शङ्करप्रसादतः अकारादिहकारान्तं मातृकावर्णसंयुतं शिवस्तोत्रमिदं पुण्यं यः पठेत् स सुखी भवेत् शिवनामावली दिव्यां महादेवेन गुल्फितां यः कण्ठे धारये रम्यां शिवस्तस्य प्रसीदतु अनादिमादिनायकम् इभेन्द्रचर्मवाससम् तमीश्वरं सदाशिवं नमाम्यहं महेश्वरम् उमेशमूर्ध्वरेतसं ऋषीश्वरादिवन्दितं तमेकदन्तवत्सलं नमाम्यहं महेश्वरम् तमेहिकप्रदं शिवं तमौषधीशभूषणं तमन्तकच्छिदं हरं नमाम्यहं महेश्वरम् कपर्दिनं च कामदं किरातरूपधारिणं तथैव कीर्तिदं शिवं नमाम्यहं महेश्वरम् कुमारतातमीश्वरं हिमाद्रिकूटवासिनं सदैव कृत्तिवाससं नमाम्यहं महेश्वरम् करत्नलोचनं शिवं खकुन्तलं च शङ्करं तथा च खेचरीपतिं नमाम्यहं महेश्वरम् गजेन्द्रचर्मवाससं च गङ्गवारिभूषणं गिरामधीश्वरं शिवं नमाम्यहं महेश्वरम् नमामि घस्रलोचनं तथैव घर्घरीप्रियं
तथा च घोररूपिणं नमाम्यहं महेश्वरम् नमाम्यनङ्गनाशकं विहङ्गभक्षभूषणम् सदैव सङ्कटान्तकं नमाम्यहं महेश्वरम् चकोरबन्धुशेखरं सुचारुचन्द्रभूषणम् चिताविभूतिभूषितं नमाम्यहं महेश्वरम् नमामि छत्रकप्रियं च छागवाहनस्तुतम् त्रिमूर्तिमीश्वरं शिवं नमाम्यहं महेश्वरम् जटाधरं च जाह्नवीशमीश्वरं जितेन्द्रियम् तथैव जीवरक्षकं नमाम्यहं महेश्वरम् झसध्वजान्तकं शिवं तथा च झर्झरप्रियम् त्र्यम्बकं त्रिलोचनं नमाम्यहं महेश्वरम् अनेकपापसञ्चयान्तकं सदाशिवं हरम् धनञ्जयास्त्रदायकं नमाम्यहं महेश्वरम् नटं च नाट्यदैवतं जटाधरं नटेश्वरम् जटाटवीगलज्जलं नमाम्यहं महेश्वरम् शठान्तकं च नीलकण्ठमीश्वरं स्मरान्तकम् गजादिनावगुण्ठितं नमाम्यहं महेश्वरम् प्रचण्डताण्डवप्रियं मृडम्बिकण्डुसंस्तुतं षडाश्शतातमीश्वरं नमाम्यहं महेश्वरम् नमामि धुण्डिराजतातमीश्वरं सदाशिवम् भवान्तकं च भैरवं नमाम्यहं महेश्वरम् नमामि रावणस्तुतं फलाधरेन्द्रभूषणम् तथैव जिष्णुपूजितं नमाम्यहं महेश्वरम् तपस्वी गम्यमीश्वरं च ताण्डवप्रियं शिवम् तुरीयधामदायकं नमाम्यहं महेश्वरम् सदैव शतपथप्रियं व्यथाहरं कथाप्रियम् कृशानुरेतसं शिवं नमाम्यहं महेश्वरम् दयार्णवं च दानवेन्द्रपूजितं दिगम्बरम् सदैव दीनबान्धवं नमाम्यहं महेश्वरम् धराधरेन्द्रनन्दनीपतिं च धुर्जटिं तथा भवान्तकं मखान्तकं नमाम्यहं महेश्वरम् नगेशनन्दिनीपतिं च नागराजभूषणम् सुनीलकण्ठमीश्वरं नमाम्यहं महेश्वरम् हरीशमीश्वरं शिवं च पार्वतीपतिं तथा पिनाकपाणिमीश्वरं नमाम्यहं महेश्वरम् शुपीतसर्पभूषितं पुरत्रयादिनाशकम् सुरेन्द्रपूजितं शिवं नमाम्यहं महेश्वरम् फणीन्द्रभूषणं हरं नटेश्वरं च शङ्करम् सदाशिवं त्रिलोचनं नमाम्यहं महेश्वरम् सदैव बिल्वपूजितं बुधार्जितं पुरच्छिदम् तथैव बन्धमोचकं नमाम्यहं महेश्वरम् भवं च भासुरं तथा सदैव भीमशङ्करम् भुजङ्गभूषणं शिवं नमाम्यहं महेश्वरम् महेश्वरं च मानदं च मित्रचन्द्रलोचनम् तथैव मुक्तिदं मृडं नमाम्यहं महेश्वरम् नमामि यज्ञनाशकं च यामिनीशभूषणम् युगान्तवह्निलोचनं नमाम्यहं महेश्वरम् रतिप्रियान्तकं शिवं च रामशत्रुपूजितं
सदेव रुद्रमीश्वरं नमाम्यहं महेश्वरम् ललाटपट्टपावकं तथैव लाशकं शिवं सदेव शम्भुमीश्वरं नमाम्यहं महेश्वरम् वसन्तमित्रदाहकं विभूतिदेहभूषणं वृषध्वजं च शङ्करं नमाम्यहं महेश्वरम् शशाङ्कमौलिमीश्वरं च शाम्भवीप्रियं शिवं तथैव शूलधारिणं नमाम्यहं महेश्वरम् षडाश्यतातमीश्वरं च षाडवप्रियं हरं कपालिनं स्मरान्तकं नमाम्यहं महेश्वरम् सदाशिवं च सिद्धिदं सुरासुरेन्द्रपूजितं सदैव सोमनायकं नमाम्यहं महेश्वरम् हरं हिमाद्रिजापतिं तथा च हीरकप्रभुं हुताशने क्षणं हरं नमाम्यहं महेश्वरम् शताधिकां शिवाभिधानमालिकां पठेन्नरः सुखं लभेत जीविते शङ्करप्रसादतः अकारादिहकारान्तं मातृकावर्णसंयुतं शिवस्तोत्रमिदं पुण्यं यः पठेत् स सुखी भवेत् शिवनामावली दिव्यां महादेवेन गुल्फितां यः कण्ठे धारये रम्यां शिवस्तस्य प्रसीदतु।